Gurupyo Namaha. Welcome to your Divine Prayers channel. Let's chant together Sanskrit sloka with ease. For beginners who want to learn to chant this sloka can go through the link given in the description box. Today we will chant Sri Ramacharitra Manjari Stotra. Sri Raghavendra Swami was a great scholar and devotee. He is considered to be the avatar of Prahlada, the son of Hiranyakashipu who was killed by Sri Narasimha. The poem, composed by the saint, narrates Srimad Ramayana in 11 verses and is in the form of hymns. By reciting this short poem, one gets the benefit of reciting Srimad Ramayana and also praying to Lord Rama. श्रीमान् विष्णुः प्रजातो दशरथनृपते रामनाथोतनीतो विश्वामित्रेण मन्त्रा रुदनुजसहितस्थाटक धातुकोस्त्रं ब्रह्माज्यं प्राप्य हत्वा निशिचरनिकरं यज्ञपालो विमोच्या हल्यां शापा च भक्त्वा शिवदनुरूपयन् जानकीं नः प्रसीदेत् आयन् रामः सभार्यो ध्वनिनिजसहजैर्भार्गवेश्वासरोषा दत्त्वा सुरारीं पुरगवुतनुतस्तापसैर्भूपपुष्टैः कल्याणानन्तधर्मो गुणलवरहितः प्राणिनामन्तरात्मे त्याद्युक्तश्चाभिषेके पुरजनमहितो मह्यतामेव चोभिः कैकेयी प्रीतिहेतोः ससहजनुर्भजो वल्कलीयानरण्यं गङ्गातारी गुहाचः कृतरुचिरजटो गीष्पतेः पुत्रमान्यः तीत्वा कृष्णां प्रयातो वतु निजममलं चित्रकूटं प्रपन्नं स्वां भाभे भ्रातरं त्वं श्रुतजनकगतिः शान्त्वयन्युक्ततीतः दत्त्वास्मै पादुके स्वे क्षितिभरनकृतौ पेशतं काकनेत्रं व्यस्याराज्यो त्रिनाम्नो वनमतसमितो दण्डकं तापश्रेष्ठं कुर्वन् हत्वा विरातं कलकुलदमनं याचितस्तपसाग्रैस्तेषां दत्त्वा भयं स्वानसिदनुरिषुदीन् यानगस्त्यात् सपायात् आसीनः पञ्चवट्यामकुरुत विकृतां राक्षसीं योद्विसप्त क्रव्यादानप्यनेकानतकरमवदितूषणं च तिशीर्षं मारीचं मार्गरूपं दशवदनरुता माकृतिं भूमिजाम्याम् अन्विष्यन्नाथगोत्रं स्वगतिमथनयन् मामवेद्घनन् कबन्धम् पम्पातीरं स गच्छन्निह कृतवसतिर्भक्तितुष्टः सवर्यै दत्त्वा मुक्तिं प्रकुर्वन् हनुमत उदितं प्राप्तसुग्रीवसख्यः सप्तश्चित्वा सालान् विधिवरबलिनो वालेभित्सूयसूनुं कुर्वाणो राज्यपालं समवतु निवसन् माल्यवत्
कन्दरेऽसौ नीत्वा मासान् कपीसा निहदसहरितः प्रेष्यसीतां विचित्या यातश्रीमद्तनो मद्गिरमतसमनुश्रुत्य गच्छन् कपीन्द्रैः सुग्रीवाद्यैरसाङ्ख्यैर्दशमुखसहजं मानयन्नब्धिवाचा दैत्यज्ञः सेतुकारी रिपुपुररूदवेद्वानैर्वैरिघाती भग्नं कृत्वा दशास्यं गुरुतरवपुषं कुम्भकर्णं निहत्य प्रध्वस्ताशेषनागं पदकमलनतं तास्यमानन्द्य रामः सर्वानुज्जीवयन्तं गिरिधरमनगश्चाञ्जनेयं कपीन् स्वान् विज्ञानास्त्रेण रक्षन् समवतु दमयं लक्ष्मणाश्चक्रशत्रुम् क्रव्यादान् गणन्न सङ्ख्यानपि दशवदनं ब्रह्मपूर्वैः सुरेशैः पुष्पैराकीर्यमानो हुतवः विमलमाप्यसीतां विधाय रक्षोनाथं स्वभक्तं स्वपुरमतगतः पुष्पकस्तः समस्तैः साम्राज्ये चाभिषिक्तो निजजनमखिलं मानयन् मे गतिः स्यात् रक्षन् शोणीं समृद्धां नुत उत मुनिभिर्मानयन् वायुसूनुं प्रेष्यादित्यात्मजादीन् व्यतनुत भरतं यौवराज्येऽनुमान्य कार्ये सौमित्रिमातस्वगतितकृतरिग्नोत शत्रुघ्नो यो हत्वासौ दुष्टशूद्रं द्विजसुतकुभवेत् कुम्भजान्मालबारी यज्ञं तन्वन्त्रिकोटिर्व्यतुदत भरताद्यैः सुरानीसवाक्या ध्यास्यन्दामा त्रिपुरं भुजिमतसनयन् नात्मसून् स्वराज्ये कृत्वा श्रीहनुमद्रुतविमलचलच्चामरच्छत्रशोभी ब्रह्माद्यैः स्तूयमानो निजपुरविलसत्पादपद्मोऽवतान् इति श्रीरामचरित्रमञ्जरीलेशतः कृता राघवेन्द्रेण यतिना भूयाद्रामप्रसाददा यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव श्रीरामा नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व श्रीरामा अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष श्रीरामा. Let's chant together Hare Krishna Mahamantra 3 times for the welfare of all living beings. Hare Krishna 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 Hare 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 Rama
Rama Rama Hare Hare, Hare Krishna Krishna, Krishna Krishna Hare Hare, Hare Rama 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 Hare Hare, Hare Krishna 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 Hare Hare, Hare Rama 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 Hare Hare. Hope you could follow along with me in chanting this sloka. More in queue. If you enjoyed this video, please like, share and click on the bell icon to subscribe and show your support.